श्रीललितासहस्रनामस्तोत्रम् ध्यानम् अरुणाम् करुणातरङ्गिताक्षीम् धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरामृताम् मयूखैः अहमित्येव विभावये भवानी ध्यायेत्पद्मासनस्ताम् विकसितवदनाम् पद्मपत्रायताक्षीम् हेमाभाम् पीतवस्त्राम् करकलितलसध्येमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनं भवामि श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम् ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निपुण्यसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्वला मनोरूपेक्षु कोदण्डा पञ्च निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कच कुरुविन्दमणिश्रेणीकनकोटीरमण्डित अष्टमीचन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मर माङ्गल्यगृहतोरणचिह्निका वक्त्रलक्ष्मीपरीवाह चलन् वीनाभलोचना नम चम्पक पुष्पाभनाशादण्डविराजिता ताराकान्ति तिरस्कारि नासाभरणभासुरा कदम्बमञ्जले क्लिप्तकर्णपूर्वमनोहरा ताटञ्चयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभावि कपो न भूः नवविद्रुमबिम्बश्रीण्यकारिरदनच्छदा कर्पूरवीठिकामोदसमाकर्षद्दिगन्तरा निजसंलापमाधुर्य विनिर्भक्षितकच्छपि मन्दस्मितप्रभापूरमज्जत्कामेश मानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकम्धरा कलकाङ्गदकेयूरकमीयभुजान्विता रत्नग्रैवेय चिन्ताकलोलमुक्ता का फलान्विता कामेश्वर प्रेम रत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालि लता फलकुचद्वयी लक्षरोमलता धारता समुन्मेय मध्यमा स्तनभारदळन्मध्यपट्टबन्धवलित्रया रत्न किङ्किणिकारण्यरशनाकामभूषिता कामेश ज्ञातसौभाव्यमार्तगोरुद्वयान्विता माणित्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतॄणाभजन्धिका गूढुल् पूर्वपृष्ठजयिष्णुप्रपदान्विता नखतीथिति सञ्छन्न नमज्जनतमो गुणा पदद्वयप्रभाजाल पराकृतसरोरुहा सिञ्ज्ञानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळीमन्दगमना महालावण्यसेवतिः सर्वारुणालवज्जाङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नकरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मा समस्थिता महापद्माकवीसंस्था कलम्बवनवासिनी सुधासागरमध्यस्था कामाक्षीकामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धुरव्रज अश्वारोढ़ाधिष्टिताश्व कोटिकोटि विरा मृजा चक्रराजधरूढ़ा सर्वा युद्धपरिष्कृता गेल चक्रधरूढ़ा मन्त्रीणी परिसेविता गिरि दंडनाधा पुरस्कृता पुरष्कृता ज्वालामादिनी ताक्षत्त वंधी प्राकारमज्जगा भण्ड शक्ति विक्रम नित्यापराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बाविरचितविषङ्गवधतोषिता विशुक्रप्राणहरणवारा वै वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वर महागणेश भण्डासुरेन्द्र निर्मुक्तशस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्ध स भण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादिदेव संस्तुतवैभवा हरनेत्राग्निसन्दग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठाधक्कटिपर्यन्तमध्यकूटस्वरूपिणि शक्तिकूटैकतापनुलकक्ष्यधोभागधारिणि मूलमन्त्रात्विकामूलकूटत्रयटलेबला कुलामृतैकरसिका कुलसङ्केतपालिनि कुलाङ्गना कुलान्तस्थाकौलिनि